अम्ब, एतस्य गीतस्य किं वैशिष्ट्यम्? बालौ, स्वतन्त्रतायाः आन्दोलने सर्वे देशभक्ताः एतद् गीतं मन्त्रमिव गायन्ति स्म। सम्प्रति अपि इदं गीतं श्रुत्वा गीत्वा च वयं सर्वे भारतीयाः प्रेरिताः भवामः। माता, वन्दे मातरमिति गीतस्य अर्थः इतिहासः च कियान् महान् अस्ति खलु? अम्ब, आवाम् अस्माकं राष्ट्रध्वजस्य विषये अपि किञ्चित् ज्ञातुमिच्छावः। साधु, अधुना वयं भारतमातुः त्रिवर्णध्वजस्य च विषये जानीमः। एषा अस्माकं वत्सला भारतमाता। अहो, अस्माकं भारतमातुः माहात्म्यम्। साक्षात् पर्वतराजः हिमालयः मुकुटरूपेण अस्याः मस्तके शोभते। अस्याः चरणौ प्रक्षालयति स्वयं रत्नाकरः समुद्रः। भारतभूमौ महेन्द्रः, मलयः, सह्यः, रैवतकः, विन्ध्यः, अरावलिः इत्यादयः श्रेष्ठाः पर्वताः विराजन्ते। अत्रैव गङ्गा, यमुना, सरस्वती, सिन्धुः, ब्रह्मपुत्रः, गण्डकी, महानदी, नर्मदा, गोदावरी, कृष्णा, कावेरी इत्यादयः पवित्राः नद्यः प्रवहन्ति। नद्यः अपि अस्माकं मातरः इव। अयोध्या, मथुरा, हरिद्वारं, काशी, काञ्ची, अवन्तिका, वैशाली, द्वारिका, पुरी, गया, प्रयागः, पाडलीपुत्रं, विजयनगरम्, इन्द्रप्रस्थं, सोमनाथः, अमृतसरः इत्यादीनि मङ्गलानि तीर्थक्षेत्राणि नगराणि च भारतभूमौ एव शोभन्ते। एतेषां तीर्थक्षेत्राणां धूलिं ललाटे स्थापयितुं विविधेभ्यः प्रदेशेभ्यः असङ्ख्याः जनाः आगच्छन्ति।